ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। विद्वज्जनेभ्यः जिज्ञासुभ्यः मुमुक्षुभ्यश्च नमांसि भूयांसि। अद्य भारतीय परंपरायां कश्चित् महत्वपूर्ण दिवसः गुरुपूर्णिमा व्यासपूर्णिमा इति च विद्वज्जनैः ज्ञातमेव। अस्मिन् दिने ज्ञानदातॄणां गुरूणां सम्माननं संस्मरणं च अस्माकं विहितम्। गुरुर्ब्रह्मा गुरुर्विष्णुः इति सदाशिवसमारम्भाम् इति च श्लोकद्वयेन या प्रार्थना क्रियते सा गुरोः प्राधान्यं वैशिष्ट्यं च सूचयति। किमिदं प्राधान्यम्, अध्यात्मशास्त्रे गुरोः स्थानं किम् इति किञ्चित् परिशीलयामः। ब्रह्माण्डपुराणे गुरुपूर्णिमायाः विषये एवं पश्यामः। भगवता व्यासेन वेदानां विभजनेन भागवतादीनां च रचनेन पुराणानां ग्रथनेन च महान् ज्ञानभाण्डारः निर्मितः। अतो व्यासः गुरूणां गुरुः इति परिकीर्तितः। अतः केचित् मुनयः भगवन्तं व्यासम् एवं पपृच्छुः, हे भगवन्, केन रूपेण भवतः पूजनं कर्तुं शक्नुमः इति। तदा भगवता व्यासेन एवम् उक्तं, भवद्भिः सर्वैः स्वकीयानां गुरूणां पूजनेन एव मम पूजा कृता भवति इति। स्वकीयान् गुरून् पूजयन्तु, गुरुः साक्षात् ज्ञानस्रोत एव इति वदति। गुरोः पूजनार्थं भगवता व्यासेन एव आषाढशुद्धपूर्णिमा गुरुपूर्णिमा रूपेण निर्धारिता इति ब्रह्माण्डपुराणे पश्यामः। अस्मिन् दिवसे अस्माकं गुरूणां पूजनेन संस्मरणेन वा तद्वारा साक्षात् भगवतः व्यासस्य पूजा कृता भवति। गुरुशब्दस्य अर्थः अपि परिशीलनीयः। अज्ञानान्धकारस्य निवर्तकः गुरुः इति वयं जानीमः एव। सा तस्य शब्दस्य व्युत्पत्तिः। यद्यपि गणितशास्त्रस्य रसायनशास्त्रस्य अन्यस्य शास्त्रस्य वा अध्यापनाय कश्चित् अध्यापकः भवति, सः गुरुशब्दभाक् न भवति। तस्यापि सम्माननं यद्यपि अस्माकं सम्मतमेव, तथापि अस्मिन् अवसरे अर्थात् अध्यात्मशास्त्रविषये अस्माकं ज्ञानगुरूणामेव सम्माननम् अत्र लक्षितं भवति। अत्र कारणम् एवं वर्तते। अस्माकं पुरुषार्थेषु परमपुरुषार्थः मोक्षः। धर्मस्य अर्थस्य कामस्य आचरणे अपि शास्त्राणि सन्ति, तानि धर्मशास्त्राणि। धर्मानुष्ठानपूर्वकं कथम् अर्थकामयोः लब्धिः इति तानि शास्त्राणि सूचयन्ति। तत्र विधिनिषेधानाम् उल्लेखनं, निषिद्धकर्मणां प्रायश्चित्तानि इत्यादीनि उक्तानि। तस्मिन् मार्गे गमनागमनसंज्ञितः संसारः एव भवति। परमपुरुषार्थस्य साधने गुरोः महती आवश्यकता भवति। परन्तु अयं गुरुः अन्येभ्यः विलक्षणः। स गुरुमेवाभिगच्छेत् समित्पाणिश्रोत्रियं ब्रह्मनिष्ठम् इति श्रुतिः। ज्ञानिनः तत्त्वदर्शिनः इति भगवान् श्रीकृष्णः वदति। स्वयं तीर्णः परान् तारयति इति लोकोक्तिश्च वर्तते। अस्मिन् मार्गे कश्चित् विलक्षणः गुरुः अपेक्षितः। अस्मिन् मार्गे इत्युक्ते अध्यात्ममार्गे कश्चित् विलक्षणः गुरुः अपेक्षितः। अत्र गमनागमनं न वर्तते। अवगतिरेव गतिः इति वदन्ति शङ्कराचार्याः। अवगतिः इत्युक्ते सम्यक् ज्ञानम्, अवगतिरेव लब्धिः इत्युक्तं तैः। अवगतेः सिद्ध्यर्थं शास्त्रज्ञानस्य अपेक्षया अन्तःकरणशुद्धिः, नैर्मल्यं, निश्चलत्वं, तत्पूर्वकः आत्मविचारः अपेक्षितः। चित्तशुद्ध्यर्थं कर्मयोगः, निश्चलत्वाय ध्यानयोगः, आत्मज्ञानार्थं श्रवणादित्रयम् इत्युक्ते श्रवणमनननिधिध्यासनानि इत्येवम् अस्माकं प्रणाली। अध्यात्मशास्त्रे लौकिकशास्त्रेष्विव
विषयविज्ञानेन अन्तःकरणस्य पूरणं न भवति। विषयविमर्शः नित्यानित्यवस्तु विषयाणां विवेकः भवति। विवेकः एव वैराग्यं प्रति नयति। तदनन्तरं शमादिविषयाणां सम्पादनं विहितं। श्रद्धा वित्तस्य मुमुक्षोः गुरूपसदनं विहितं। यथा लौकिकशास्त्रेष्वपि पूर्वपरिज्ञानं परीक्ष्यते, एवमेव अध्यात्मविद्यायामपि पूर्वपरिपक्वता परिशील्यते। अस्य शिष्यस्य नित्यानित्यवस्तुविवेकः वर्तते न वा, शमादिकं किञ्चित् सम्पादितं न वा, श्रद्धालुः मुमुक्षुर्वा इत्येवं शिष्यचित्तपरिपाकपरीक्षणं क्रियते गुरुणा। अध्यात्मविद्यायाः वैलक्षण्यम् इदमेव। अस्मिन् मार्गे शिष्यस्य अन्तःकरणसंस्करणं भवति। मन एव अस्माकं बन्धमोक्षयोः साधकम् इत्यतः मनःशुद्धेः अन्ततो गत्वा मनोनाशस्य च प्रणाली अत्र दृश्यते। अहं मम इति अभिमाननाश एव मनोनाशः इति विद्यारण्याः वदन्ति जीवन्मुक्तिविवेके। चित्तपरिपाकस्य अवधिः मनोनाश एव। उर्वारुकमिव बन्धनान् मृत्योः इत्यपि उक्तं। यथा पक्वः उर्वारुकः वल्याः बन्धनात् मुक्तो भवति, तथैव मनोनाशानन्तरं साधकः मुक्तो भवति। उर्वारुकस्तु कालक्रमेण तूष्णीं कालक्रमेण एव पक्वः भवति। साधकस्य गुरोः पर्यवेक्षणमपेक्षितम्। मनोनाशस्य पर्यवेक्षकः श्रोत्रियः ब्रह्मनिष्ठश्च भवति। अतः अस्मिन् मार्गे एकत्र श्रवणादिकं प्रचलति, युगपत् अन्तरङ्गसाधनानि शमादीनि भवन्ति। यथा कश्चित् वनमाली फलानां पर्यवेक्षणं करोति, कृमिकीटादिभिः संवलितानि औषधादिभिः संस्करोति, कृमिकीटादीनाम् अपसारणं करोति। एवमेव गुरुरपि चित्तपरिपाकस्य परीक्षको भवति, चित्तमलस्य अपसारणे सहायको भवति। एवम् अन्यशास्त्राणाम् अपेक्षया अध्यात्मशास्त्रे गुरोः वैलक्षण्यं वर्तते। एवं विशुद्धसत्त्वः ब्रह्मवित् साधकः ईश्वरं गुरुम् आत्मानं च अविभक्तज्ञानस्वरूपेण विजानाति। व्यासपूर्णिमायाः अनन्तरं प्राचीनप्रणाल्याः अनुसारेण चातुर्मास्यमपि विहितम्। अयं प्रावृट्कालः इत्यतः आचार्याणां लोकसञ्चारः न भवति। शिष्याध्यापनं शास्त्र अनुसन्धानमेव भवति। अतः अस्माभिरपि चातुर्मास्यसमये भाष्याणाम् अध्ययनं कर्तव्यरूपेण स्वीकृतं चेत् श्रेयस्करं निःश्रेयसकरं च भवति। भारतीयपरम्परायां बौद्धैः, जैनैः, सिख् जनैरपि अस्मिन् दिवसे गुरुपूर्णिमा नाम्ना गुरुपूजनं क्रियते। सिख् गुरुणा गोविन्दसिंहेन भगवान् व्यासः चतुर्मुखब्रह्मणः अवताररूपेण कीर्तितः। एवं भारतीयानां सर्वेषां ज्ञानसम्प्रदायः दृश्यते। अस्मिन् शुभावसरे सर्वेभ्यः जिज्ञासुभ्यः पुनः अभिनन्दनानि व्याहरामि। गुरुर्नाम न केवलं देहेन्द्रियसङ्घातः, अपि तु वैदिककालात् अविच्छिन्नरूपेण प्रवहत् किञ्चित् ज्ञानस्रोतः। अस्य ज्ञानस्रोतसः अविच्छिन्नगत्या अग्रे नयनम् अस्माकमेव कर्तव्यं भवति। अस्मिन् अवसरे केवलं गुरूणां कीर्तनं, सहस्रनामादीनां पठनं, पादपूजनम् इत्यादिकमेव पर्याप्तं न भवति। तावदेव अलमिति बहवः चिन्तयन्ति। अतः अस्माभिः अस्माकम् आचार्याणां कीर्तनस्य अपेक्षया अथवा कीर्तनेन साकम् इत्यपि वक्तुं शक्नुमः। तेषां ग्रन्थानाम् अध्ययनं करणीयं। ज्ञानस्रोतः अप्रतिहतरूपेण अग्रे नेतुम् अधुनातनकाले मार्गे समुत्पन्नान् विघ्नान् परिहर्तुं च प्रयत्नः करणीयः इति विज्ञापयन् सर्वेभ्यः नमस्कारान् निवेदयन् उपसंहरामि। नमस्काराः।